गजाननाय नमः दूर्वायुग्मं पूजयामि। हरसूनवे नमः दत्तूरपत्रं पूजयामि। लंबोदराय नमः बदरीपत्रं पूजयामि। गुहाग्रजाय नमः अपामार्गपत्रं पूजयामि। गजकर्णकाय नमः तुलसीपत्रं पूजयामि। एकदन्ताय नमः चूतपत्रं पूजयामि। विकटाय नमः करवीरपत्रं पूजयामि। भिन्नदन्ताय नमः विष्णुक्रान्तपत्रं पूजयामि। वटवे नमः दाडिमीपत्रं पूजयामि। सर्वेश्वराय नमः देवदारुपत्रं पूजयामि। फालचंद्राय नमः मरुवकपत्रं पूजयामि। हेरंबाय नमः सिन्धुवारपत्रं पूजयामि। शूर्पकर्णाय नमः जाजीपत्रं पूजयामि। सुराग्रजाय नमः गंडकाय नमः अर्जुनपत्रं पूजयामि। कपिलाय नमः अर्कपत्रं पूजयामि। श्रीगणेश्वराय नमः 21 పత్రాణి పూజయామి। ఇక్కడికి పుష్పం అంటే మామూలుగా 21